सर्वेषु नष्टेषु कलौ च खलधर्मिणि पाषण्ड प्रचुरे लोके कृष्ण एव गतिर्मम क्लेच्छाक्रान्तेषु देशेषु पापैकनिलयेषु च सत्पीडाव्यग्रलोकेषु कृष्ण एव गतिर्मम गङ्गादितीर्थवर्येषु दुष्टैरेवावृतेष्विह तिरोहितादिदैवेषु कृष्ण एव गतिर्मम अहङ्कारविमूढेषु सत्सु पापानुवर्तिषु दावपूजार्थयत्नेषु कृष्ण एव गतिर्मम परिज्ञाननष्टेषु मन्त्रेष्वव्रतयोगिषु तिरोहितार्थदेवेषु कृष्ण एव गतिर्मम नानावादविनष्टेषु सर्वकर्मव्रतादिषु पाषण्डैकप्रयत्नेषु कृष्ण एव गतिर्मम अजामिलादिदोषाणां नाशकोऽनुभवे स्थितः व्यापिताखिलमाहात्म्यः कृष्ण एव गतिर्मम प्राकृताः सकला देवा गणितानन्दकं बृहत् पूर्णानन्दो हरिस्तस्मात् कृष्ण एव गतिर्मम विवेकधैर्यभक्त्यादि रहितस्य विशेषतः पापासक्तस्य दीनस्य कृष्ण एव गतिर्मम सर्वसामर्थ्यसहितः सर्वत्रैवाखिलार्थकृत् शरणस्थसमुद्धारं कृष्णं विज्ञापयाम्यहम् कृष्णाश्रयमिदं स्तोत्रं यः पठेत् कृष्णसन्निधौ तस्याश्रयो भवेत् कृष्ण इति श्रीवल्लभो ब्रवीत्। इति श्रीमद्वल्लभाचार्य विरचितं श्रीकृष्णाश्रय स्तोत्रं सम्पूर्णम्। Jai Shri Krishna. If you like this video, then please subscribe to our channel and don't forget to hit the bell icon. If you want to contribute to the next project of Pushtivrum, then you can contribute by clicking this icon. Till then, keep watching, stay tuned. Jai Shri Krishna.